वदिः पितरं मोदमातरं मानः प्रियास्तन्मोरुद्ररेरिकः मानतो ते तनयमानया युधिमानो गोघुमानो वध्वे घोरेरिकः मानो वेदानुद्रवामिनो वधेरः विपन्तः तदमिद्वाह वामहे नमो हिरण्यवाहवे शेनान्यदिझञ्जवदय नमो नमः वृथेभ्यो अरिकेशेभ्यः पशूनां वदय नमो नमः पिञ्जराय विधेमते स्वकेनं वदय नमो नमः भरिकेशायो पवेदिने पुसानं वदय नमो नमः वमृषाय व्याधिने नानं वदय नमो नमः भवजेते जगतां वदय नमो नमः रुद्राय ददाय न क्षेत्राणां पतये नमो नमः सुताय हेन्देवनानां पतये नमो नमः रोहिताय तवतय विक्षाणां पतये नमो नमः भुवन्तय वारस्वतायोगदेन पतये नमो नमः भान्त्रिणे वाणिज्याय कक्षाणां पतये नमो नमः उच्चरघोकाय क्रान्धय देवतेनां पतये नमो नमः कृता यतया धावते सत्त्वनां पतये नमो नमः कामानाय निवादिनयदिनेन पतये नमो नमो निखङ्गिणे च घुधिनमताक्षिणे कवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नेप्याय च नमः कुल्याय च शरचाय च नमो नमः देयाय च दीप्याय च नमः ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमः मध्यमाय च बगलभाय च नमः जगन्याय च पुण्याय च नमः तोभ्याय च प्रतिदुर्जाय च नमः जाम्याय च धेम्याय च नमः यजावशन्याय च नमः भुर्वरजाय च खल्याय च नमो वन्याय च कक्षाय च नमः तरवाय च प्रतिचरवाय च नमः आशुकेणाय च शूरताय च नमः शूराय च वभेदीहने च नमो विल्मिने च कवचिने च नमो वार्मिणे च वरुथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुभ्याय च धनन्याय च नमः दिग्णवे च प्रमिषाय च नमो निकाङ्गिणे च कोदिनमताक्षिणे कवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च वत्याय च नमः कात्याय च नीप्याय च नमः कुल्याय च शरशाय च नमो नादेयाय च वै चन्ताय च नमः कुप्याय च त्वत्याय च नमो मेघ्याय च विद्युत्याय च नमो वृखाय च वृखाय च नमो वात्याय च रेक्ष्याय च नमो वास्तुवाय च वास्तुवाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शाङ्गवे च पशुपतय च नमो उग्राय च भीमाय च नमो ग्रेवदाय च दुरेवदाय च नमो हन्त्रे च हनीयते च नमो वृखेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शाम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमो नमः ॐ भवानी शङ्कराय नमो नमः महामृत्युञ्जयाय नमो नमः ॐ त्र्यम्बकं यजामहे सुगन्धे पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युमुखे अमामृतात् ॐ हुं जुं सः ॐ भूर्भुवः स्वः ॐ त्र्यम्बकं यजामहे सुगन्धे पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युमुखे अमामृतात् ॐ स्वः भुवः भुः सः जुं ॐ मृत्युञ्जय महादेवं त्राहि मां शरणागतां जन्म मृत्यु जरा व्याधि पीडितं कर्मबन्धनैः ओंकारबिन्दुषयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं सेवा
श्री ओंकाराय नमो नमः जय जय श्री भवानी शंकराय नमः सांब सदाशिवाय नमः श्री शांब सदाशिवाय नमः शौराष्ट्र शोभनाथं च त्रितैले मल्लिकार्जुन उज्जैन्यं महङ्कालम् ओंकारं ममलेश्वरा वरल्यां वैद्यनाथं जडाकिन्यं भीमशङ्करा शेतुबन्धे तु रामेश्वं नागेश्वं द्वारकावने वाराणस्यां तु विश्वेशं त्र्यम्बकं गौतमेतटे हिमालये केदारं रस्ते सन्तु शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठेन चाप्तजन्माकथं पापामेश्वरेण विनाश्यते भवानी शङ्कराय नमः साम्ब सदाशिवाय नमः जय जय श्री रुद्राय नमः महादेवाय नमः ओं नमः शिवाय ओं नमः शिवाय ओं नमः शिवाय ओं नमः शिवाय नमः।